ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञविभागयोगः। क्षेत्रक्षेत्रज्ञविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। यथा सर्वगतं सौक्ष्म्यात्। यथा सर्वगतं सौक्ष्म्यात्। आकाशं नोपलिप्यते। आकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे। सर्वत्रावस्थितो देहे। तथात्मानोपलिप्यते। तथात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा सर्वगतं सौक्ष्म्यादाकाशं नोपलिप्यते। सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येकः। यथा प्रकाशयत्येकः। कृत्स्नल्लोकमिमं रविः। कृत्स्नल्लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नम्। क्षेत्रं क्षेत्री तथा कृत्स्नम्। प्रकाशयति भारत। प्रकाशयति भारत। यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः। यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः। क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत। क्षेत्रक्षेत्रजयोरेवम्। क्षेत्रक्षेत्रजयोरेवम्। अन्तरं ज्ञानचक्षुषा। अन्तरं ज्ञानचक्षुषा। भूतप्रकृतिमोक्षं च। भूतप्रकृतिमोक्षं च। ये विदुर्यान्ति ते परम्। ये विदुर्यान्ति ते परम्। क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा। क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। क्षेत्रक्षेत्रजयोरेवमन्तरं ज्ञानचक्षुषा। भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः। क्षेत्रक्षेत्रज्ञयोगो नाम त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। अथ चतुर्दशोऽध्यायः। गुणत्रयविभागयोगः। गुणत्रयविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। परं भूयः प्रवक्ष्यामि। परं भूयः प्रवक्ष्यामि। ज्ञानानां ज्ञानमुत्तमम्। ज्ञानानां ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे। यज्ञात्वा मुनयः सर्वे। परां सिद्धिमितो गताः। परां सिद्धिमितो गताः। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम्। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य। इदं ज्ञानमुपाश्रित्य। मम साधर्म्यमागताः। मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते। सर्गेऽपि नोपजायन्ते। प्रलये न व्यथन्ति च। प्रलये न व्यथन्ति च। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।